सिन्दूरारुणविग्रहां त्रिनयनां माणिक्यमौलिस्फुरत्तारानायकशेखरां स्मितमुखीमापीनवक्षोरुकां पाणिभ्यामणिपूर्णरत्नचषकं रक्तोत्पलं बिप्रतीम् सौम्यां रत्नकटस्थरक्तचरणां ध्यायेत्परामम्बिकाम् अरुणां करुणादरङ्गिताक्षीं धृतपाशाङ्कुशपुष्पबाणचापाम् अणिमादिविरावृतां मयूखैः अगमित्येव विपापये भवानीम् ध्यायेत्पद्मासनस्तां विकचितवदनां पद्मभद्रायदाक्षीम् हेमाभां पीतवस्त्रां करकलितलसत्येमपद्माम्बराङ्गीम् सर्वालङ्कारयुक्तां सततमपयदां भक्तनम्रां भवानीम् श्रीविद्यां शान्तमूर्तिं सकलसुरनुदां सर्वसम्पत्प्रदात्रीम् सकुङ्कुमविलेपनामलिकचुम्बिकस्तूरिकां समन्दहदिदेक्षणां सचरजापपाशाङ्कुशाम् अशेषजनमोगिनीम् अरुणमाल्यपूषाम्बराम् जपाकुसुमपासुरां जपविदौ स्मरेदम्बिकाम् ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः श्रीं श्रीललिताम्बिकाय नमः श्रीम्